विष्णु सहस्रनामम पार्ट 2 धर्मकृत्तर्मकृत्तर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिस्सत्त्वस्तस्य मो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभूतगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरिजित्पुरुषोत्तमः विनयोजय सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्बो नन्दनात्मा महोदर्शयोऽन्तकः अजो महारः स्वाभाव्यो जितानित्यप्रबोधनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः कृबलस्कृबसात्यक्षो महाशृङ्गः कृताङ्कितः महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गपीरो गानो भुक्चक्रगदाधरः वेदास्वाङ्गो जिदकृष्टुजिरसङ्गच्चनोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महास्वरः भगवान् बहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्जदिसत्तमः सुधन्वाकण्डपरशुद्धारुणो ब्रवीणप्रदः पिविक्स्पिक् सर्वदिक्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः सामनिर्वाणं बेजजम्यचक् सन्न्यासकृच्चमशान्तो नष्टा शान्तिपरायणम् शुभाङ्गः शान्तिदश्रेष्ठा कुमुदः कुवलेशयः रोहितो गोपतिर्गोप्ता वृषभाक्षो विषप्रियः अनिवर्ती निवृद्धात्मा संशेक्दाक्षेण कृच्छिवः श्रीवक्षवक्षा श्रीवास श्रीपतिः श्रीमताम्बरः श्रीरश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्धनेश्वरः विचिदात्मा विजयात्मा सत्कीर्तिस्किन्नचंचयः उदीर्णः सर्वदा सक्षोरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अच्छिष्मानच्चितः कुम्भो विशुद्धात्मा यशोधरः अनिरुद्धो प्रतिरतः प्रद्युम्नोऽमितविक्रमः बालनेमिनिहावीरः सौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामबालः कामीकान्तकृतागमः कामदेवः कामबालः कामीकान्तकृतागमः अनिर्देश्यो विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मवित् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोयगः महाकृतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं सुशिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहवी सत्कृतिस्तत्ता सत्पूतिस्तत्परायणः शूरशेरो यदुश्रेष्ठः सन्निवासः स्वयमुनः भूतावासो वासुदेवः सर्वासुनिरयो नरः दट्पः दट्परो दृप्तो दुद्धरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अमेकमूर्तिरव्यक्तः शतमूर्तिश्शताननः एकोनैकस्य वक्कः किं यत्तत्परमुत्तमं लोकबन्धुर्लोकनाथो माधो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गच्चन्दनाङ्गदी वीरः विषमशून्यो विताशीरचरच्चलः
अमानी मानदो मान्यो लोके स्वामी तिलोगतिः कुमेदामेद जोदन्यः सत्यमेदादरादरः भूर्भुवः तेजो विश्वोद्गरिधरः सर्वषष्ठपिताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रदः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदवितेकपात् समावर्तो निविद्यात्मा दुर्जयो दुरधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारङ्गस्तुदन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा गीतकर्मा गीतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वालचनः शृङ्गी जयन्तः सर्वविजयी सुवर्णविन्नुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः सव्यः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः कामः अमृतांशोऽम्लवपुः सर्वज्ञः सर्वतोमुखः सुलभश्चुतच्चिद्दच्चत्तुदिच्चत्तुतापनः नक्रोधो तुम्बरोच्छ्वच्चच्चाणूरान्निषूदनः सहस्राक्षी सत्त्वजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनकोचिन्तो भयकृद्भयनाशनः अनिर्बृहत्कृतस्थूलो गृणभिर्निर्बलो महान् अचजस्वति दस्याश्च पापंशो वंशवर्धनः भारभृद्गतितो योगी योगीशः सर्वकावकः आश्रमशमनः श्रामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो द्वन्द्वो दमितादरः अपराजितः सर्वसो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहाय स चिज्योति सुरुचिर्बुधभुक्विभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुक्भोक्तः सुखजोनैकजोग्गजः अनिर्विन्नः सदा श्रीलोकाधिष्ठानमद्भुतः समात्सनादनतमः कपिलः कपिरव्ययः स्वस्ति स्वस्ति किट् स्वस्ति स्वस्ति बुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्रीयुक्तं योजितशासनः सप्तातिगः सप्तसहस्रचिनः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणहस्तमिनाम्बरः वित्वक्तभो वीतभयः पुण्यश्रवणकीर्तरः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीरितमन्युर्भयापहः चतुरश्रोर्गपीरात्मा विजशो व्याधिशो विजः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः सप्रजागरः ऊर्ध्वगः सप्तताचार्यः पार्वतः पणवपरः प्रमाणं प्राणनिलयः प्राणकृत्पारजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युधरादिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहवः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुत्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिस्वयं जातो वैकारः सामगायनः देवकीनन्दनः षष्ठाशीतिशः पापनाशनः सङ्गभिन्नन्दकी चक्री शाङ्गधर्मागदाधरः रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमेति वनमाली गति शाङ्गी सङ्गी चक्री च नन्दकी
श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गतिशाङ्गी सङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गतिशाङ्गी सङ्गी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नामारायण ओम नमैति नमोऽस्तु अनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः ओम नमैति आर्ताविषन्नाचिलास्तभीतां घोरेषु च व्याधिषु वर्धमानाः संकीर्तनाराय शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि।